Harihi Om Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Simple meaning of Dasakam 51, Sloka 4. The boys, seeing the massive body of the python, mistook it for a mountain and its wide open mouth for a cave. Out of curiosity, they unknowingly entered inside. தசகம் 51 ஸ்லோகம் 4 எளிய அர்த்தம். சிறுவர்கள் பாம்பின் பெரிய உடலை ஒரு மலை என்றும் திறந்த வாயை ஒரு குகை என்றும் நினைத்து ஆவலுடன் உள்ளே சென்று விட்டனர். श्रीमन् नारायणीयं दशकं 51 श्लोका 4 महाचलप्रतिमतनोः गुहानिभ महाचलप्रतिमतनोर्गुहानिभ प्रसारित प्रथितमुखस्य कानने प्रसारितप्रथितमुखस्य कानने महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकात् गताः मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि कुमारकाः किमपि विदूरगे त्वयि मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि महाचलप्रतिततनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य
प्रथितमुखस्य कानने मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकात् गताः कुमारकाः किमपि विदूरगे त्वयि